फास्ट आसले मु ग्रुप कॉल करला मते विदा कर जा पर ठीक दरकार आज्ञा आइयो कौन तुम आइयो हरी बोला देवानो यथा सदामिद्भिः आसन्न परायवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरुजूयतां देवानाग्नो रातिरधीरो निवर्तताम् देवानाग्नो शक्यामुपासे इमादयं देवाना आयुः प्रतिरन्तु जीवसे तां पूर्वयानि विदाहुमहे वायानुतरामदिति मध्यमाश्रितम् आर्यमानो यथा वेदसामवृद्धे रक्षिता पायुरारध्वस्तस्थैः स्वस्ति न इन्द्र हरि बोलो हरि बोलो हरि हरि बोलो हरि भद्रं कर्णे विशृणयाम देव भद्रं पश्येम जगत्काः स्थिरैरङ्गैः सुष्ठुवाग् स्वस्तनोर्भिः व्यसेमहि देवहितं ददायुः तदमिन्नो शरदो अन्ति देवाजतरान् सकराजरसन्तनो नाम पुत्रासो यतरा पितरो भवन्ति मानो मधियारीकतर्जुगन्तो अदितिघोर अदिति अंकारित्यामजरति माता सपिता सपुत्रः विश्वे देवा अजरति पंच जना मजरति जानित्वं जो शान्तिरन्तारित्यग्नो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः सामा शान्तिरेधि यतो यत समीहसे ततो न अभयं कुरु तन्नास्योर्माम् अमृतं गमयम्